प्रारम्भं कुर्मः वा? महोदय, भवतां चित्रं किञ्चित् अधः अर्धमागच्छति। वस्तुतः अहं सम्यक् रूपेण स्थापितवान् नास्ति। अधुना सम्यक् आगच्छति? आं महोदय। अहं पठन् आसं यत् के संयुक्ताः सन्ति अधुना पर्यन्तं, तदेव हस्ते आसीत्। भवतु कः मङ्गलाचरणं करोति? आं निवेदयामि महोदय। अद्यतनं मङ्गलाचरणं कर्तुम् अहं श्रीमतः अजित नारायण महोदयान् निवेदयामि। एते महोदयाः संस्कृतभारत्यां देवगृहजनपदस्य संयोजकाः सन्ति। इदानीं निवेदयामि मङ्गलाचरणं कर्तुम्। नमः सर्वेभ्यः। ॐ डिं डिं डिमकतडिं बडिं बडमडु पाणौ सदा यस्य वै ॐ फूं फुमकत सर्पजालहृदयम् घं घं घण्टाध्वनम् भं भं भमकतभं बभं वनयनम् कारुण्यपूर्णाकरम् बं बं बमकतभं बभं वनयनम् ध्यायेत् सदा शङ्करम् ध्यायेत् सदा शङ्करम्। आम्, इतः परं जायमानः अस्ति, तस्मिन् समये देवगृहतः एषः शङ्करस्य स्तुतिं श्रावितवान्। भवतु सर्वेषां कल्याणाय भवेत्। अस्तु। आम्, इदानीम् अहम् अद्यतनीं कक्षां स्वीकर्तुं महोदयान् सादरं निवेदयामि महोदय। धन्यवादः। सम्प्रति सन्धे निर्माणस्य विषये चिन्तनं जायमानमस्ति। सन्धि अर्थात् यथा व्याकरणे सन्धि भवति सः न, अपितु नाट्यकथावस्तुनि यः सन्धि भवति तद्विषये अत्र विवेचनमस्ति। धनञ्जयेन प्रतिपादितं यत् पञ्च अर्थप्रकृतयः भवन्ति। यदि टिप्पणी पुस्तिका स्यात् तदा लेखनं कर्तुं शक्यते। एकस्मिन् भागे अर्थप्रकृतयः, पुनः अवस्था, पुनः सन्धयः। पंच अर्थप्रकृतयः अपि सन्ति, पंच अवस्थाः अपि सन्ति, पुनश्च पंच सन्धयः अपि सन्ति। तर्हि अर्थप्रकृतयः सन्ति पंच: बीजं, बिन्दुः, पताका, प्रकरी, कार्यं च। अवस्थाः अपि पंच सन्ति: आरंभः अथवा प्रारंभः, यत्नः अर्थात प्रयत्नः, तृतीय अवस्था भवति प्राप्त्याशा, चतुर्थी अवस्था भवति नियताप्ति, पंचमी अवस्था च फलागमम्। फलागम आगम तर्हि फलागम। पुनः तथैव पंच सन्धयः भवन्ति।
मुखम प्रतिमुखम गर्भः विमर्शः अस्य अन्यः अपि एकं नाम मिलति अवमर्शः इति। तर्हि विमर्शः भवेत् अवमर्शः वा भवेत्। तथैव पञ्चमम् अस्ति निर्वहणम् अथवा उपसंहार अथवा उपसंहृति। तर्हि निर्वहणं भवेत्, उपसंहारः भवेत्, उपसंहृतिः वा भवेत्। इत्थं नामानि सन्ति। तर्हि पंच अर्थ प्रकृतयः अभवन्, पंच अवस्थाः अभवन्, पंच च संधयः। अर्थ प्रकृतयः यथा उक्तवान् आसम् यत् एता पंच अर्थ प्रकृतयः प्रयोजन सिद्धि हेतवः भवन्ति। प्रयोजनं किं भवति? फलम्। तर्हि नाटकस्य किमपि तु फलं भवत्येव। तर्हि प्रयोजनस्य सिद्ध्यर्थं याः साधन रूपेण प्रयोजनस्य सिद्ध्यर्थं हेतुभूता याः भवन्ति साः कथ्यन्ते अर्थ प्रकृतयः। तर्हि एतेषां पंच अर्थ प्रकृतीनां नाम क्रमशः अस्ति बीजं बिन्दुः पताका प्रकरी कार्यं च। पुनः द्वितीयं तत्त्वं भवति अवस्था। अवस्था अर्थात् स्थिति। तर्हि नाट्यस्य समग्रस्य नाट्यस्य पंच अवस्थाः भवन्ति। ताः अवस्थाः क्रमशः भवन्ति आरम्भ अथवा प्रारम्भ, यत्नः अथवा प्रयत्नः, पुनः प्राप्त्याशा प्राप्तेः आशा, चतुर्थतया नियताप्ति, अन्ते फलागमः। वस्तुतः वयं यत् किमपि कार्यं कुर्मः तत्र एताः पंच अवस्थाः आगच्छन्त्येव। यथा अस्माकं मध्ये एकः जनः आचार्यकक्षायाम् अस्ति, नाम धनंजय पांडे। धनंजय पांडे। धनंजय पांडे मिश्रा। तर्हि धनंजय पांडे शास्त्री महोदय। भवतु। तर्हि तदर्थं यदि कोऽपि एम् ए कर्तुम् इच्छति तर्हि सः एम् ए कक्षायां नामाङ्कनं कारयति। तर्हि आरम्भः अभवत्। तदनन्तरं सः प्रयत्नं करिष्यति यत् केन प्रकारेण एम् ए परीक्षायाम् उत्तीर्णता भवेत्। तर्हि तदर्थं यत्नः भवति। परन्तु तत्र तृतीया अवस्था भवति प्राप्त्याशाया। तस्मिन् समये मनसि एतादृशी स्थितिः जायते यत् प्राप्ति भविष्यति न वा भविष्यति, अथवा प्रथम श्रेणीं प्राप्स्यामि न वा प्राप्स्यामि। तर्हि तत्र प्राप्तेः आशा
दोलायमाना तर्हि तृतीया स्थितिः भवति प्राप्त्याशाया। अधुना परीक्षा प्रचलति, परीक्षा सम्यक् रूपेण संपन्ना जाता है, तदा तस्य मनसि जायते यत् अधुना तु परीक्षा सम्यक् जाता अस्ति, अहं निश्चयेन प्रथम श्रेणीं प्राप्स्यामि इति। तदा एषा या स्थितिः भवति सा स्थितिः भवति नियताप्ति, निश्चितम् आप्ति। अधुना तु फलं तु निश्चयेन प्राप्स्यामि एव, तर्हि एषा स्थितिः भवति चतुर्थी स्थितिः। अन्ते किं भवति? फलागमः जायते, फलस्य प्राप्तिः जायते। तर्हि अनेन प्रकारेण कस्मिन्नपि कार्ये प्रायः पंच अवस्था पंच स्थितयः भवन्ति, तथैव नाट्ये अपि पंच अवस्था भवन्ति। अधुना धनञ्जयेन उक्तमस्ति यत् एकाम् अर्थप्रकृतिं स्वीकरोतु, पुनश्च एकाम् अवस्थां स्वीकरोतु। द्वयोः मेलनेन एकस्य सन्धेः निर्माणं क्रमशः। तर्हि किं भवति? बीजम् इति अर्थप्रकृतिः, आरम्भः इति अवस्था, द्वयोः मेलनेन मुखं सन्धिः। पुनः बिन्दुः अर्थप्रकृतिः, यत्नः अवस्था, द्वयोः मेलनेन प्रतिमुख सन्धिः। पुनः पताका अर्थ प्रकृत्या सह प्राप्त्याशायाः मेलनेन, प्राप्त्याशावस्थायाः मेलनेन गर्भसन्देह निर्माणं भविष्यति। तथैव प्रकरी इति अर्थ प्रकृत्या सह नियताप्तिः इति अवस्था आगमिष्यति, तदा अवमर्श संधि अथवा विमर्श संधि आगमिष्यति। अन्ते च किं भविष्यति? कार्यम् इति अर्थ प्रकृति भविष्यति, फलागमः इति अवस्था भविष्यति, पुनश्च द्वयोः मेलनेन उपसंहृति अथवा निर्वाणम् इति संधि भविष्यति। तर्हि इत्थं धनञ्जयेन प्रतिपादितम् अस्ति यत् इत्थं पंच अर्थ प्रकृतयः क्रमशः पंच अवस्थाभिः मिलित्वा क्रमशः पंच संधीनां निर्माणं कुर्वन्ति। अन्येपि इत्थमेव नाट्यशास्त्रकाराः विवेचनं कृतवन्तः सन्ति, परन्तु इदं सम्यक् नास्ति। यतोहि अर्थ प्रकृतिषु पताका अर्थ प्रकृति भवति, प्रकरीचक अर्थ प्रकृति भवति। पताका अर्थ प्रकृति विषये अहम् उक्तवान् आसम्, व्यापि प्रासंगिकं वृत्तं पताकेत्यभिधीयते। प्रासंगिकं तद् वृत्तं यत् व्यापि बहु दूरपर्यन्तं गच्छति, तादृशी कथा, तादृशी घटना पताका। यथा रामकथायां सुग्रीवस्य उपाख्यानं पताका इति स्वीक्रियते।
प्रकरिका भवति लघु लघु घटना मध्ये मध्ये आगत्य मूल कथा का भवति आधिकारिकी कथा। तर्हि आधिकारिकी या कथा भवति मूल कथा तस्याः संवर्धनं कुर्वन्ति प्रकरिरूपेण याः घटनाः आगच्छन्ति यथा रामकथायां शबरी इत्यस्य आख्यानम् अथवा तस्य नाविकस्य आख्यानं धीवरस्य इत्थम् एतादृश्यः घटनाः प्रकररूपेण भविष्यन्ति। अधुना अत्र धनञ्जयेन उक्तमस्ति यत् यदा गर्भसन्धेः निर्माणं भवति अर्थात् तृतीयः यः सन्धिः अस्ति गर्भः तस्य निर्माणे किं भवति प्राप्त्याशा भवति पुनश्च प्राप्त्याशा अवस्था भवति पताका च अर्थप्रकृति तर्हि पताका अर्थप्रकृति प्राप्त्याशा च अवस्था अनेन गर्भसन्धेः निर्माणं भवति। अधुना वयं विचारं कुर्मः यदि रामकथा अस्माकं मनसि अस्ति सा कथा तु अस्त्येव तदा वयं जानीमः यत् सुग्रीवस्य कथा किष्किन्धाकाण्डतः आगच्छति। तत्र एषा घटना अर्थात् सुग्रीवस्य घटना पश्चात् आगच्छति परन्तु अन्तपर्यन्तं भवति। अतएव व्यापी प्रासंगिकं वृत्तम् अस्ति बहुकालपर्यन्तं सुग्रीवस्य कथा आगच्छति अतः पताका अस्ति तत्र हानिः नास्ति परन्तु शबर्याः कथा अथवा नाविकस्य कथा तु पूर्वम् आगच्छति तर्हि प्रकरी एव पूर्वम् आगता। अतः एव केचन नाट्यशास्त्रकाराः कथयन्ति यत् इत्थं यदि वयं कथयामः यत् एकैकशः अर्थप्रकृतीनाम् एकैकशः अवस्थाभिः सह मेलनं भविष्यति तदा क्रमशः सन्धीनां निर्माणं भविष्यति तन्न भवितुमर्हति। पुनश्च बहुषु नाटकेषु पताका अपि न भवति बहुषु नाटकेषु प्रकरी अपि न भवति तर्हि कथं भविष्यति। अतः एव एषः सिद्धान्तः सम्यक् न प्रतिभाति। अतः एव अनेके नाट्यशास्त्रकाराः कथितवन्तः सन्ति यत् अर्थप्रकृतीनां योगदानम् अस्ति परन्तु अर्थप्रकृतेः अवस्थया मेलनेन सन्धीनां निर्माणं भवति इदम् उचितम् अस्ति। अतः एव केवलम् अवस्था दृष्ट्या एव सन्धेः निर्माणं भवति इति। तर्हि एषः एव सिद्धान्तः सम्यक् प्रतिभाति परन्तु अस्माकं यः ग्रन्थः अस्ति तत्र तु इदमेव उक्तमस्ति अतः एव तद्दृष्ट्या एव वयं पठामः परन्तु तत्र यः विषयः उक्तः अस्ति सः विषयः पूर्णतः ग्राह्यः नास्ति।
अहं चिन्तयामि यत् एषः विषयः स्पष्टः जातः अस्ति, परन्तु धनञ्जयानुसारं क्रमशः पंच अर्थ प्रकृतिभिः सह क्रमशः पंच अवस्थानां मेलनेन पंच संशयः जायन्ते। अधुना पुस्तकं स्वीकरणीयम्। इतः पूर्वम् एकं वृत्तम् अहं वक्तुमिच्छामि। अद्य अहम् एकं महत् कार्यं समापितवान् अस्मि। एवं मनसि बहु आह्लादः अस्ति। प्रायः एकमासतः साहित्य अकादमीतः एकं कार्यम् आगतम् आसीत्। इदमस्ति किं भवति? पप्पु दृश्यते? आं महोदय दृश्यते। कल्पवल्ली कल्पवल्ली समकालिक कल्पवल्ली समकालिक संस्कृत काव्य संकलना। अस्य संकलनकर्ता अस्ति राजेन्द्र मिश्र, विराजो राजेन्द्र मिश्र। बृहत् कार्यमस्ति, बहु सूक्ष्म फॉन्ट् मध्ये इदं सर्वम् अस्ति। अत्र अस्ति किम्? अस्य ज्ञानं भवेत् एतदर्थमेव कथयामि। अत्र साम्प्रतिके काले ये संस्कृतस्य कवयः सन्ति तेषां कवितानाम् अत्र संग्रहः अस्ति। सर्वाः कविताः न सन्ति, चिताः कविताः। तर्हि अस्य संकलनं राजेन्द्र मिश्र महोदयः कृतवान्। बहु श्रमं कृत्वा इदं कार्यं तेन सम्पादितम् आसीत्। परन्तु यदा साहित्य अकादम्याः परामर्शदात्री समित्याः मीटिंग आसीत्, तदा ते दृष्टवन्तः यत् अत्र तु बहूनां कवीनां कविताः सन्त्येव नहीं। तेषु अनेके तादृशाः सन्ति ये साहित्य अकादमी पुरस्कारेणापि पुरस्कृताः सन्ति। प्रतिवर्षं तत्र 23 भाषाः सन्ति। 23 भाषाणां कस्यापि एकस्य रचनायाः चयनं भवति, तस्यां भाषायां पुरस्कार प्राप्त्यर्थम्। अतः संस्कृतस्यापि कोऽपि रचनाकारः चितः भवति। तर्हि तेषामपि रचना बहूनाम् अत्र नासीत्। तदा साहित्य अकादमी विचारं कृतवती, निर्णयं स्वीकृतवती यत् अस्य द्वितीयस्य भागस्य प्रकाशनं भवेत्। तदेव कार्यं मदुपरि आगतम् आसीत्। मया इत्थमेव कार्यं विस्तृतं कार्यं बहुभिः वर्षैः कृतम् आसीत्। तस्य प्रायः एकमास पूर्वं प्रूफ रीडिंग इत्यस्य कृते सामग्री आगता आसीत्। अद्य अहं समाप्य
निश्चिंतः जातः। परन्तु अधुना अपि न वक्तुं शक्यते यत् मया सर्वे कवयः चिताः एव सन्ति। यतोहि न केवलं समग्रे भारते अपितु विश्वस्यापि अनेकेषु देशेषु एतादृशाः विद्वांसः सन्ति ये निरन्तरं काव्यरचनायां निरताः सन्ति। समग्रे भारते तु अस्त्येव, संस्कृतं कस्यापि एकस्य क्षेत्रस्य भाषा नास्ति। एकः जनः तु इत्थम् उक्तवान् आसीत् यदि केवलं भवान् संस्कृतं जानाति सम्पूर्णे भारते भ्रमणं कृत्वा भवतः मध्ये यत् किञ्चिदपि कथ्यं स्यात् तस्य कोऽपि ज्ञाता भविष्यति। यतोहि सम्पूर्णे भारते न्यूनातिन्यूनं धार्मिक कार्यस्य कृते तु संस्कृतम् अस्त्येव। दक्षिण भारते अपि धार्मिक कार्येषु संस्कृतस्य व्यवहारं कुर्वन्ति जनाः। तर्हि इत्थं संस्कृतं समग्रे भारते अस्ति। अतएव कोणे कोणे जनाः काव्यरचनायां निरताः सन्ति। कोऽपि कथं जानीयात् यत् कुत्र कः कविः अस्ति। सम्पूर्णे झारखण्डे अपि अहं न जानामि यत् कति जनाः एतादृशाः सन्ति ये काव्यरचनायां व्यापृताः सन्ति इति। अतएव यथा राजेन्द्र मिश्रस्य संकलनायां प्रश्नः आसीत् सः प्रश्नः ममापि संकलनायां भविष्यति। परन्तु तत् चिन्तयित्वा यदि संकलना न स्यात् तदा जनाः कथं ज्ञास्यन्ति यत् अधुना कुत्र कुत्र केन केन प्रकारेण संस्कृते कवयः काव्यरचनां कुर्वन्तः सन्ति। अतएव द्वितीयः भागः मया सन्नद्धीकृतः। तस्य अद्य मया प्रूफ् रीडिङ्ग् इत्यस्य समापनं कृतमस्ति। अहं पैक् कृत्वा अधुना स्थापितवान् अस्मि। साहित्य अकादम्यै प्रेषयिष्यामि। तस्य अधुना मुद्रणं भविष्यति। अस्तु, इदं महत् कार्यं प्रायः एकमासतः चलति स्म। अहं कृतवान्। अतएव बहु अधुना सन्तोषस्य विषयः अस्ति। अस्तु, मध्ये क्षेपकरूपेण इदं उक्तवान्। परन्तु अस्यापि ज्ञानं स्यात्। यतोहि साहित्य अकादमी या संस्था अस्ति सा केन प्रकारेण कार्यं करोति, तत्र काः भाषाः सन्ति, तत्र केन प्रकारेण पुरस्कारादिकं मिलति, अस्य ज्ञानं भवेत्। एषः अभिराज राजेन्द्र मिश्रः यः अस्ति सः अस्मिन् वर्षे पद्मश्री सम्मानेनापि सम्मानितः। एषः अधुना प्राप्तावकाशः अस्ति। शिमला मध्ये निवसति। सः हिमाचल विश्वविद्यालये प्रोफेसर हेड आसीत्। यद्यपि सः प्रयागराजस्थः अस्ति, पुनः पूर्वं सः इलाहाबाद विश्वविद्यालये एव संस्कृतस्य प्राध्यापकः आसीत्। सम्पूर्णानन्द संस्कृत विश्वविद्यालये सः कुलपतिः अपि आसीत्। सः राष्ट्रपति सम्मानेनापि सम्मानितः अस्ति। तर्हि एतादृशः अभिराज राजेन्द्र मिश्रः अस्मिन् वर्षे पद्मश्री उपाधि सम्मानेन सम्मानितः। विगते वर्षे प्रोफेसर ब्रिजेश कुमार शुक्ल महोदय यः लखनऊ विश्वविद्यालये सम्प्रत्यपि संस्कृत विभागाध्यक्षः अस्ति। सः पद्मश्री सम्मानेन सम्मानितः। इत्थं विगते वर्षे अपि कोऽपि
संस्कृतज्ञः पद्मश्री सम्मानेन सम्मानितः अभवत् अस्मिन्नपि वर्षे। इत्थम् अनेके जनाः संस्कृतस्य सन्ति ये पद्मश्री सम्मानेन सम्मानिताः सन्ति अथवा पद्मविभूषणादि सम्मानेनापि सम्मानिताः सन्ति। तेषां चर्चा नाहं करोमि, परन्तु एषः विषयः आगतः अतः एव उक्तवान् अस्मि। अस्तु, सम्प्रति एतस्मिन् विषये धनञ्जयः किं कथयति सन्धीनां निर्माणविषये। अर्थप्रकृतीनां विवेचनं तु पूर्वं जातमस्ति, क्रमशः न जातम्। यतोहि तत्र कथावस्तुनः विवेचने कथावस्तु द्विधा भवति, आधिकारिकी प्रासंगिकी च। तत्र प्रासंगिकी कथा द्विधा भवति, पताका प्रकरी च। अनेन प्रकारेण सः पताकायाः प्रकर्याः च विवेचनं कृतवान् अस्ति, परन्तु अर्थप्रकृतिदृष्ट्या तु पताकायाः विवेचनम् अग्रे अभविष्यत्। तर्हि इत्थम् अर्थप्रकृत्याः विवेचने एषः क्रमस्य पालनं न कृतवान्। पताकायाः विवेचनं कृतवान् अस्ति, प्रकर्याः विवेचनं कृतवान् अस्ति, तदनन्तरं बीजस्य बिन्दोः अन्ते कार्यस्य कृतवान् अस्ति। अधुना अवस्थानां विवेचनं एषः विधास्यति इति। अत्र अस्ति यत् बीज बिंदु पताकाख्य प्रकरी कार्यलक्षणा अर्थ प्रकृतयः पंच ता एताः परिकीर्तिताः। अतएव केवलं गणना अत्र अस्ति यत् एताः पंच अर्थ प्रकृतयः परिकीर्तिताः सन्ति। पुनः अवस्था का एतस्मिन् विषये अत्र उच्यते। अवस्था पंचकार्यस्य प्रारब्धस्य फलार्थिभिः फलस्य प्राप्त्यर्थं ये प्रयत्नमानाः सन्ति ते फलार्थिनः। तर्हि फलार्थिभिः प्रारब्धस्य कार्यस्य पंच अवस्थाः भवन्ति। नाट्ये यत् कार्यमस्ति यस्मिन् विषये धनञ्जयेन उक्तमस्ति यत् कार्यमर्थात् फलम्। अहम् उक्तवान् आसम् यत् कार्यम् इति फलम् एषः धनञ्जयः स्वीकरोति। यद्यपि भरतमुनिः कार्यम् इत्यस्य अभिप्रायं मनुते समारम्भः इति, परन्तु अत्र कार्यं यदस्ति तदर्थं यः समारम्भः भवति, आरम्भः भवति, केन आरम्भः क्रियते? फलार्थिना। फलस्य प्राप्त्यर्थं कः प्रयत्नं करोति? यः नायकः भवति। तर्हि नायकः यदा फलस्य प्राप्त्यर्थं यत् कार्यं स्वीकृतवान् अस्ति तदर्थं यत् आरम्भादिकं करोति तत् सर्वम् अवस्थारूपेण भविष्यन्ति। अतएव अवस्था पंच कार्यस्य प्रारब्धस्य फलार्थिः। तर्हि पंच अवस्थाः काः सन्ति तस्य उल्लेखः अस्ति अत्र। आरम्भ यत्न प्राप्त्यासा नियताप्ति फलागमाः। आरम्भ यत्नः प्राप्त्यासा
नियतापि फलानि च। अहं तु लेखं कृतवानेव अस्मि, सर्वे सम्भवतः अधुना पर्यन्तं सर्वेषां स्मरणे अपि आगतं स्यात्। काः पञ्चार्थपूर्तयः, काः पञ्चवस्था, के च पञ्चसंज्ञाः। तर्हि प्रथमावस्था का अस्ति, तस्मिन् विषये अत्र उच्यते, धनञ्जयेन उक्तमस्ति, औत्सुक्यमात्रमारम्भः फललाभाय भूयसे। भूयसे फललाभाय, बारंबार फल प्राप्त्यर्थम् औत्सुक्यमात्रम् आरम्भः। औत्सुक्यं यत् इदं कार्यं मया करणीयम् इति अस्य आरम्भः यः भवति, सा एव अवस्था आरम्भावस्था इति। कस्यापि क्रियस्य यदा वयम् आरम्भं कुर्मः तदा सा अवस्था आरम्भः अस्ति। किमपि कार्यं स्यात्, तदर्थम् अस्माकं यः आरम्भः भविष्यति, सा अवस्था आरम्भावस्था भविष्यति। तर्हि किमर्थम् आरम्भः भवति? फललाभाय, फलस्य प्राप्त्यर्थम्। यस्य सम्बन्धः साक्षात् तेन नास्ति, परन्तु केवलम् एकवारं स्मारणार्थम् अहं कथयामि यत् न्यायदर्शने अनुमान प्रकरणे अनुमानस्य भिन्न भिन्न दृष्ट्या भेदाः सन्ति। तत्र स्वार्थानुमानं परार्थानुमानं च अस्ति। स्वार्थानुमानं भवति यत् अहं व्याप्तिं स्मरामि, पुनः व्याप्ति स्मरणद्वारा स्वयं ज्ञानं करोमि यत् पर्वते धूमः दृश्यते, अर्थात् तत्र वायुः अस्ति। परन्तु यदा अन्यस्य कृते अनुमानं क्रियते तदा भवति परार्थानुमानम्। परार्थानुमाने किं भवति? पंचवाक्यानि भवन्ति। यथा अत्र पंचवाक्यानि सन्ति तथैव तत्र पंचवाक्यानि। तर्हि प्रथमं वाक्यं किं भवति? प्रतिज्ञा इति। का भवति प्रतिज्ञा? यद् अन्ते गत्वा फलं भविष्यति। अत्रापि आरम्भे किम् अस्ति? किमर्थम् आरम्भः? किं निमित्तम् आरम्भः? फलनिमित्तम् आरम्भः। तर्हि अन्ते गत्वा फलस्य प्राप्ति फलागमः भविष्यति। तर्हि फलागमस्य या स्थितिः अस्ति, सा स्थितिः एव आरम्भे अस्ति। किमर्थम् आरम्भः? कस्यापि कार्यस्य आरम्भः किमर्थं? फलस्य प्राप्त्यर्थम्। अतएव तत्र यत् अस्ति प्रतिज्ञा, तस्य अन्ते निगमने निगीर्णं तत्र भवति। तत्र पञ्च अस्ति सन्ति: प्रतिज्ञा, हेतु, उदाहरणम्, उपनय, निगमनं च। तर्हि प्रतिज्ञा अस्ति यत् पर्वतः धूमवान्, पर्वतो वह्निमान्। अत्र कारणं दीयते, हेतुः दीयते धूमात्, धूमवत्वात् वा। अन्ते गत्वा तु इदमेव सिद्धं भवति यत् पर्वतः वह्निमान् अस्ति। अतएव प्रतिज्ञा या अस्ति अन्ते अपि तदेव अस्ति। तथैव आरम्भः यस्य अस्ति स एव आरम्भः अन्ते फल
फलागमनं करोति तर्हि यथा तत्र अस्ति तथैव अत्रापि अस्ति। तत्र चतुर्थी स्थितिः भवति उपनयः। नयः इत्यस्य पार्श्वे अर्थात् या नीति अस्ति, यः नयः अस्ति तस्य उप समीप यथा उपकृष्णं तथैव उपनयः। अर्थात अधुना अहम यत् साध्यम् अस्माकम् अस्ति तस्य निकटम् अहम आगतोऽस्मि इति तथैव अत्र नियताप्तिः भवति। अधुना आप्ति निश्चिता, प्राप्ति निश्चिता। तर्हि अतएव यद्यपि पूर्णतया सम्बन्धः न्यायस्य परार्थानुमानेन नास्ति, परन्तु तथा यथा पंचवाक्यानि सन्ति प्रतिज्ञा एव निगमनं जायते तथैव अत्रापि आरम्भः फलागमः भवति। स्पष्टमस्ति? तर्हि आरम्भः यः अस्ति सः फललाभाय भूयसे नहीं, औत्सुक्य मात्रम आरंभ फललाभाय भूयसे। फललाभाय बारंबारं यः औत्सुक्यं यत् इदं मया करणीयम् अस्य आरंभः यदा भवति स एव आरंभः आरंभावस्था इति वक्तुं शक्यते। अग्रे यत्नः अथवा प्रयत्नः, प्र इति उपसर्गे कृते प्रयत्न, शुद्ध विशुद्ध। तर्हि प्रयत्नस्तु तदा प्राप्तौ व्यापारोति तदा त्वरान्वितः। तत् अप्राप्तौ आरम्भं कृतवान् त्वरितमेव फलस्य प्राप्तिः भविष्यति किम्? तदर्थं प्रयत्नः करणीयः भवति। इत्थं नास्ति यत् एमए कक्षायां नामाङ्कनं जातम् तदनन्तरं परीक्षाफलम् आगतं, इत्थं न भविष्यति। तथैव नाट्यफलस्य प्राप्त्यर्थमपि आरम्भः भवति, परन्तु आरम्भे जाते यत्नः भवेत्। तर्हि तस्मिन्नपि कार्यस्य यथा यत्नः भवति तथैव नाट्यवस्तूनि अपि फलस्य प्राप्त्यर्थं यः यत्नः भवति सः यत्नावस्था अस्ति, प्रयत्नावस्था अस्ति। अत्र किमस्ति? अस्य लक्षणं किं दत्तमस्ति धनञ्जयेन? प्रयत्नस्तु तत् तदप्राप्तौ तत् अप्राप्तौ। अधुना पर्यन्तं तस्य फलस्य प्राप्तिः न जाता अस्ति। तर्हि प्रयत्नस्तु तदप्राप्तौ व्यापारः अति त्वरान्वितः। तदर्थं यः अस्माकं त्वरया शीघ्रतया क्षिप्रतया यः व्यापारः भवति, यः व्यवसायः भवति, तदर्थं ये उपायाः अस्माभिः क्रियन्ते ते व्यापाराः एव यत्नाः प्रयत्नाः वा कथयितुं क्षमः भवन्ति। अत्र अस्ति किं? तदप्राप्तौ तत् अप्राप्तौ। प्राप्तिः न जाता अस्ति। प्राप्तिः अभवत् तर्हि फलस्य प्राप्तिः जाता न। यावत्पर्यन्तं फलस्य प्राप्तिः न जाता अस्ति तावत् तदर्थं यः प्रयत्नः अस्ति एतदर्थं यः अस्माकं प्रयासः अस्ति, प्रयासे अपि अच्छा भवतु कार्यं तु आरब्धं जातमेव भविष्यति कार्यं तथा न भविष्यति।
तदर्थम त्वरा भवेत्, शीघ्रता भवेत्। मे कक्षायां नामाङ्कनं जातं तर्हि जातं, वर्षद्वयानन्तरं परीक्षा भविष्यति भविष्यति न, तन्न भविष्यति। तदर्थम् अधुना तु वर्षद्वयानन्तरं परीक्षा न भवति, अस्माकं समये वर्षद्वयानन्तरं परीक्षा भवति स्म। साक्षात् अधुना तु सेमेस्टर् अस्ति, षड्मासेभ्यः एव परीक्षा जायते। तर्हि भवतु, तर्हि इत्थं तदर्थं यः निरन्तरं प्रयासः प्रचलति सः एव यत्नः। द्वितीय अवस्था यत्न। तृतीय अवस्था भवति प्राप्त्यास। प्राप्त्यासायां किं भवति? उपायापाय शङ्काभ्यां प्राप्त्यासा प्राप्ति संभवः। उपायापाय शङ्का, उपाय अपाय कथ्यते। उपायं चिन्तयेत् धीमान् अपायमपि चिन्तयेत्। किमपि साध्यं यदस्ति तत्कृते जनः धीमान् उपायं करोति, परन्तु मध्ये अपायाः आगमिष्यन्ति, तेषामपि कल्पना क्रियते। तान् अपायान् कथं वयं दूरीकरिष्यामः? एमे कक्षायाम् अध्ययनं करणीयम् अस्ति, प्रतिदिनम् अध्ययनं भवेत्, परन्तु प्रतिदिनं चलचित्रम् इत्यस्य दर्शनं न भवेत्, तर्हि अपायस्य नाशः अपि भवेत्। उपायापाय शङ्काभ्यां, परन्तु उपायः आगच्छति तो अपायः अपि तु आगच्छत्येव, व्यवधानानि तु आगच्छन्त्येव। यदा कदापि पुस्तकानाम् अभावः जायते, यदा कदापि धनस्य अभावः जायते, तर्हि एते अपायाः अपि भवन्ति। तर्हि उपायः अपि अस्ति, अपायः अपि अस्ति। तर्हि उपायापाय शङ्काभ्यां द्वयोः मध्ये प्राप्त्यासा प्राप्ति संभवः। तथापि कष्टम् अस्ति, तथापि अध्ययनं सम्यक् रूपेण जायमानमस्ति। अधुना प्राप्तेः आशा तु प्रतीयते। एतादृशी या स्थितिः भवति सा स्थितिः एव प्राप्त्याशा भवति, यस्याम् अवस्थायां प्राप्तेः सम्भवः विराजते, प्राप्तिः भविष्यति इति मनसि भावः आगच्छति। तर्हि तृतीया अवस्था भवति प्राप्त्याशायाः, प्राप्तेः आशा। पुनः चतुर्थी स्थितिः अस्ति अपायाभावतः प्राप्तिर्नियताप्तिः सुनिश्चिता। अधुना किं भवति? अपायस्य अभावः, ये अपायाः, ये विघ्नाः, ये अन्तरायाः आगताः आसन्, तेषां सर्वेषां मया निराकरणं कृतम्। अधुना किं भविष्यति? अपायस्य अभावानन्तरं प्राप्तिः सुनिश्चिता जायते, निश्चयेन प्राप्तिः भविष्यति। ऐसा स्थितिः जायते, तर्हि ऐसा स्थितिः एव नियताप्तिः, निश्चिता आप्तिः। नियत अर्थात् निश्चिता आप्तिः। अधुना प्राप्तिः तु निश्चयेन भविष्यत्येव, यतोहि मया सर्वेपि अपायाः दूरीकृताः सन्ति। अतएव अपायानां नाशनात् इदं सिद्धं जायते यत्
अधुना निश्चयेन अहं फलं प्राप्स्यामि इति, अतएव चतुर्थी अवस्था भवति नियताप्ति, निश्चिता आप्ति। अधुना प्राप्ति पूर्णतया सुनिश्चिता अस्ति। तर्हि चतुर्थी स्थितिः अस्ति। पंचमी स्थितिः किं भवति? समग्र फल संपत्ति फल योगो यथोचिता, यथा उचिता। तदनुसारं समग्र फल संप्राप्ति, फल संपत्ति, समग्रस्य फलस्य संपत्ति सर्वे अपि दोषा ये सन्ति अथवा बाधक तत्वानि यानि आसन्, सर्वेषां बाधक तत्वानां नाशे जाते अधुना फलस्य योगः भविष्यति, तदा फलागमः भविष्यति। अर्थात् अन्ते किं भवति? यत् सर्वेषां विघ्नानां नाशे जाते अन्ततः फलस्य योगः भवति, फलागमः जायते, इत्थं फलागमावस्था जायते। भवतु एतावदेव। अधुना सन्धीनां निर्माणं कथं भवति, अस्य विवेचनम् अग्रे भविष्यति। अस्तु, यदि कोऽपि प्रश्नः स्यात् सः भवेत्। मध्ये मध्ये जनानां न्यूनता जायमानमस्ति। आं महोदय, आगच्छन्ति गच्छन्ति अपि। कथा यथा सत्यनारायण कथायां भवति तथैव अस्ति। प्रणमामि सर, अद्य अहमपि विलम्बेन आगतम् अद्य। सत्यनारायण न सत्यनारायण कथा सर्वं न अद्य विंशतिनिमेष अहमपि विलम्बेन आगतवान्, परन्तु यथा किम् उक्तवन्तः साहित्य अकादमी विषये तत्सर्वं न श्रुतवान्। अन्ते प्रसाद वितरण समये आगतः। सूत्रमस्ति समासे, तत्र अस्ति पात्रे सविता, पात्रे अस्ति, पात्रे सविता। तत्र व्यङ्ग्यः अस्ति यत् भोजन काले सः यः उपस्थितः जायते सः पात्रे सवितः इति कथ्यते। कदापि कुत्रापि अन्यत्र निवसति, परन्तु भोजन काले उपस्थितः भवति। फल प्राप्ति समय उपस्थितः जातः, कार्य समय अनुपस्थितः आसीत्। कोऽपि प्रश्नः स्यात् मनसि कस्यापि? भारती जी? आं महोदय। नहीं, दर्शने तु भवती वारं वारं प्रश्नं करोति स्म। सत्यनारायण कथा इव नास्ति कक्षा महोदय। बहु सम्यक् कक्षा अस्ति, बहुत फलप्रद कक्षा अस्ति। अरे हास्यं न भविष्यति तर्हि? हाँ, हास्यं तु भवेत्। अहं कक्षायामपि हास्यं सर्वदैव करोमि स्म, परन्तु अधुना तु एतादृशी स्थितिः अस्ति यत् केवलम् एकालापरूपेण अहं कथयामि। सर्वे किं शृण्वन्ति, तेषां चित्तं कुत्र अस्ति, तस्य ज्ञानमेव परिज्ञानं न भवति, ज्ञानं न परिज्ञानं न भवति, यतोहि तेषां मुखमेव न दृश्यते।
म्यूट् न कृता यदा सम्यक् ध्वनि न आयाति समस्या अस्ति। अन्यथा बहूनां ध्वनि आगच्छति। अपि महोदयायाः चलदूरवाणी वारं वारं ध्वनिं करोति इति भवत्यः अपि शृण्वन्ति। अन्य कोऽपि? मधुलिका महोदया? आं महोदय, नमो नमः महोदय। भवती तु नाट्यशास्त्रं पठितवती अस्ति, भवत्याः सम्यक् सम्यक्, किन्तु सम्यक् रूपेण उपस्थापितः। तत्तु भवत्येव वारं वारं स्वयमपि वयं पठामः तदा एते विषयाः आगच्छन्ति यद् विषये वयं विचारं न कृतवन्तः आसन्, यत् अत्र इत्थमपि अस्ति, अतएव शास्त्राणां वारं वारम् अध्ययनं भवेत्। वारं वारम् एव छात्ररूपेण पठितम् और शिक्षक रूपेण पठितम्। मत्पार्श्वे एतादृशी स्थितिः अस्ति यत् दशरूपकम् अहं कदापि न पठितवान् अस्मि, न पाठितवान् अस्मि, परन्तु शोधया पठितवान्। यतोहि अहं सम्यक् रूपेण कार्यं कृतवान्, परन्तु साहित्याचार्य शास्त्री कक्षायामपि आचार्य कक्षायामपि दशरूपकं नासीत्। एम् ए कक्षायाम् आसीत्, परन्तु एम् ए कक्षायाम् अहं दर्शन समूहस्य छात्राः आसम्, अत एव दशरूपकं न पठितवान्। केवलम् एकस्मिन् एव वर्षे तथापि दशरूपकं अहं तु दशरूपकं पठितवती। दशरूपकं तु एम् ए कक्षायां पाठ्यक्रमेषु प्रायः सर्वत्र आसीत् एव। तर्हि कोऽपि प्रश्नः कस्यापि मनसि न स्यात् तर्हि महोदय, अहं प्रश्नमिच्छामि, 10 रूप्यकस्य सर्वोत्तमा टीका का अस्ति? यदि पठनार्थम् इच्छा अस्ति चेत्। अहं तु पठितवान् अस्मि भोलाशङ्करव्यासस्य टीका बहु प्राचीना अस्ति, सम्भवतः हिंदी भाषायां। तर्हि हिंदी भाषायां भोलाशङ्करव्यासस्य या टीका अस्ति सा बहु उत्कृष्टा अस्ति। मम हस्ते यत् दशरूपकम् अस्ति तस्य टीकाकारः अस्ति रामजी उपाध्यायः। एषः रामजी उपाध्यायः वाराणसीतः आसीत्, परन्तु सागर विश्वविद्यालये एषः प्रोफेसर् हेड् आसीत्। तस्य एका पुत्री मम आवासतः पार्श्वे एव विवाहिता अस्ति अधुना। सम्भवतः एषः रामजी उपाध्यायः अपि नास्ति, तस्यापि उत्कृष्टम् अस्ति। एषः आसीत् ज्ञानरञ्जन गङ्गेशः, तस्य पार्श्वे अन्यस्य टीका अस्ति। अथवा टीकाः सन्ति। डॉक्टर केशवराव मुसलगांवकर सरस्य टीका अपि सम्यक् अस्ति महोदय। महोदय तु अतीव विशिष्ट विद्वान्। यद्यपि मुसलगांवकर महोदय वस्तुतः सोऽपि दर्शनस्यैव विद्वान् अस्ति। सोऽपि डिपार्टमेंट ऑफ फिलॉसफी बनारस हिंदू यूनिवर्सिटी मध्ये सः आसीत्। अहं तेन परिचितः अस्मि। अधुना तु सः दिवङ्गतः स्यात्, परन्तु अहं मेलनं कृतवान् अस्मि। सः अतीव विशिष्ट दर्शनस्य, परन्तु दशरूपके अपि तस्य टीका अस्ति नाम प्रणमामि सर।
अद्य अहमपि सम्यक् रूपेण दृष्टवान् अस्मि। मम अस्माकं समये 10 रूप्यकं नासीत् विभागे। अहं न पठितवान् आसम् MA कक्षायां। यदा भ्राता पठन्ति स्म तस्मिन् समये आसीत्। अतएव मम गृहे पुस्तकम् अस्ति। अत्र लिखितम् अस्ति बाय डॉक्टर भोलाशंकर व्यास। चौखम्बा विद्या भवन्तः अस्ति, तस्य अनुवादं प्रायः अत्र दत्तवान् अस्ति। भोलाशंकर व्यासस्य एव वर्तते। तर्हि भोलाशंकर व्यासस्य तु टीका बहु उत्कृष्टा अस्ति। अहम् उक्तवान् आसम् एकस्मिन् दिवसे यत् भोलाशंकर व्यासः तु अद्भुतः विद्वान् आसीत्। अहं तेन सह प्रायः 10 दिनपर्यन्तम् एकवारं तत्र आसं जबलपुर मध्ये। सः बहु उत्कृष्टः विद्वान्। चौखम्बातः प्रकाशितः अस्ति। भोलाशंकर व्यासस्य एव टीका तत्र वर्तते। अस्तु जी। शान्तिमन्त्रं कुर्मः महोदय। श्रीमन्तः अजित नारायण महोदयः। आमाम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। नमः सर्वेभ्यः सर्वाभ्यश्च। मिलामः। नमो नमः महोदय। गुरु पूर्णिमा दिवसे मिलामः। जी जी प्रणमामि। हाँ महोदय। नमो नमः महोदय। नमो नमः महोदय।